वार्तावली का तमिलनाडु विधानसभा निर्वाचनाय भाजपा दलस्य AIADMK दलस्य च जातं समञ्जनम्। भाजपा दलं केवलं 20 आसन्दिकासु योत्स्यते। एतदतिरिक्तं कन्याकुमार्यां लोकसभा उपनिर्वाचने भाजपा दलस्यैव अभ्यर्थी भविष्यति। निर्वाचन राज्येषु अभ्यर्थिनां सूची समाराधनस्य अपि ह्यस्तनदिनम् आसीत्। पश्चिम बंगाले विधानसभा निर्वाचनाय ममता बनर्जी वर्यया तृणमूल कांग्रेस दलस्य अभ्यर्थिनां सूची समुद्घोषिता। असम राज्ये भाजपा दलेन 73 अभ्यर्थिनां सूची समुद्घोषिता। प्रधानमंत्री नरेंद्र मोदी अद्य गुजरातस्य केवडिया स्थानके देशस्य शीर्ष सैन्य नेतृत्वं संबोधयिष्यति। इतः पूर्वं रक्षामंत्री राजनाथ सिंह यह केवडियायां प्रवर्तमान संयुक्त कमांडर सम्मेलनस्य विवेचनासत्रे भागम् अगृह्णात्। स्वतंत्रतायाः 75 वर्षाणाम् उपलक्ष्ये देशस्य स्वतंत्रतायाः अमृत महोत्सवः आयोक्ष्यते। प्रशासनेन 49,200 सदस्यानां प्रधानमन्त्रिणः अध्यक्षतायां राष्ट्रिय समितिः समुद्घोषिता। पर्यावरणस्य वैश्विकोर्जायाः च क्षेत्रे प्रधानमन्त्रिणः नरेंद्र मोदिनः नेतृत्वं पुनरेकवारं विश्वपटले रेखाङ्कितम्। प्रधानमंत्री मोदी यह शुक्रवासरे केम्ब्रिज एनर्जी रिसर्च एसोसिएट्स वीक इति संस्थया वैश्विकोर्क पर्यावरण नेतृत्व पुरस्कारेण सम्मानितः। केंद्र प्रशासनेन ग्लोबल संस्था फ्रीडम हाउस इत्यस्याः प्रतिवेदनं भ्रामकम् असमीचीनं च घोषितम्। सर्वकारेण तस्य प्रतिवेदनस्य खण्डनं कृतमस्ति, यत्र प्रदर्शितं यत् भारतं सत्तावादं प्रति वर्धते। अपि च क्रीडावार्तासु भारत इंग्लैंड देशयोर्मध्ये अन्तिमा चतुर्थ निकषस्पर्धा अहमदाबादस्य नरेंद्र मोदी क्रिकेट क्रीडाङ्गणे प्रचलति। स्पर्धायाः द्वितीये दिवसे भारतेन 7 क्रीडकानां हानिः पुरस्सरं 94,200 धावनाङ्काः समर्जिताः। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणे अस्मिन्। अथ वार्ताः विशदीकृताः। तमिलनाडु विधानसभा निर्वाचनाय भाजपा दलस्य AIADMK दलस्य च जातं समञ्जनम्। भाजपा दलं केवलं 20 आसन्दिकासु योत्स्यते। एतदतिरिक्तं कन्याकुमार्यां लोकसभा उपनिर्वाचने भाजपा दलस्यैव अभ्यर्थी भविष्यति। तमिलनाडु राज्ये एप्रिल मासस्य 6 दिनाङ्के एकस्मिन् एव चरणे निर्वाचनं भविष्यति। मतगणना मे मासस्य 2 दिनाङ्के भविता। निर्वाचन राज्येषु अभ्यर्थिनां सूची समाराधनस्य अपि ह्यस्तनदिनम् आसीत्। पश्चिम बंगाले विधानसभा निर्वाचनाय ममता बनर्जी वर्यया तृणमूल कांग्रेस दलस्य अभ्यर्थिनां सूची समुद्घोषिता। अभ्यर्थिनां सूची समुद्घोषणायाः परं तत्र ममतया भाजपा दलं सुतरां निन्दितं। तत्रैव भाजपा दलेन असम राज्यस्य अभ्यर्थिनां सूची परिप्रकाशिता। असम राज्ये भाजपा दलेन 73 अभ्यर्थिनां सूची समुद्घोषिता। प्रधानमंत्री नरेंद्र मोदी अद्य गुजरातस्य केवडिया स्थानके देशस्य शीर्ष सैन्य नेतृत्वं संबोधयिष्यति। इतः पूर्वं रक्षामंत्री राजनाथ सिंह यह केवडियायां प्रवर्तमान संयुक्त कमांडर सम्मेलनस्य विवेचनासत्रे भागम् अगृह्णात्। असौ लोहपुरुषाय सरदार वल्लभभाई पटेलस्य श्रद्धाञ्जलिप्रदानाय स्टैच्यू ऑफ यूनिटी इत्यत्रापि गतः। सम्मेलने उद्घाटन भाषणे रक्षामंत्री चीनी सेना PLA इत्यनेन सह पूर्वी लद्दाख गतिरोधावसरे भारतीय सैनिकैः प्रदर्शित निस्वार्थ साहसस्य प्रशंसा पुरस्सरं सैनिकानां सम्मानं प्राकटयत्। स्वतंत्रतायाः 75 वर्षाणाम् उपलक्ष्ये देशस्य स्वतंत्रतायाः अमृत महोत्सवः आयोक्ष्यते। ऑगस्ट मासस्य 15 दिनाङ्कात् 22,200 पूर्वं केन्द्रसर्वकारः 75 सप्ताहेषु अमृत महोत्सवं समाचरिष्यति।
सर्वकारेण 49,200 सदस्यानां प्रधानमन्त्रिणः अध्यक्षतायां राष्ट्रियसमितिः समुद्घोषिता। तदर्थं राजपत्रितादिसूचना परिप्रकाशिता। राष्ट्रियसमितौ केन्द्रीयमन्त्रिणाम् अतिरिक्तं सर्वक्षेत्राणां गणमान्यनागरिकाः सम्मिलिताः सन्ति। समितिः अन्ताराष्ट्रियस्तरे 75तमवर्षस्मृतौ कार्यक्रमनिर्माणाय दिशां निर्देक्ष्यति। गृहमन्त्रिणः अध्यक्षतायाम् एकस्याः राष्ट्रियकार्यान्वयसमितेः घटनं प्रथमस्मरणोत्सवाय कृतम् अस्ति, यत् प्रथमामृतोत्सवाय विभिन्नमन्त्रालयैः कार्यक्रमेषु क्रियमाणनीतीनां कार्यक्रमाणां मार्गदर्शनं विधास्यति। एतदर्थं सचिवानां समितिरपि विनिर्मिता। केन्द्रप्रशासनेन ग्लोबल संस्था फ्रीडम हाउस इत्यस्याः प्रतिवेदनं भ्रामकम् असमीचीनं च घोषितं। सर्वकारेण तस्य प्रतिवेदनस्य खण्डनं कृतमस्ति, यत्र प्रदर्शितं यत् भारतं सत्तावादं प्रतिवर्धते। अस्मिन् सन्दर्भे सूचनामन्त्रालयेन भणितं यत् भेदभागारोयः नैवोचितः। भारतप्रशासनं स्वनागरिकैः सह समानव्यवहारं कुरुते। भारतसंविधानपालनपुरस्सरमेव विधिः निर्मीयते। नवदशोत्तरद्विसहस्रतमे वर्षे उत्तरपूर्वदिल्ल्यां जातानां हिंस्रघटनानां निष्पक्षम् उचिततत्परतया च परीक्षणं जायते। देशे सामाजिकान्तर्जालप्रयोगाय तत्रापि विशिष्य OTT इत्याख्यस्य फलकस्य समुचितस्तरीयव्यवहाराय सम्बद्धदिङ्निर्देशाः केन्द्रप्रशासनेन प्रख्यापिताः। एतेषु दिङ्निर्देशेषु आपत्सामग्र्याः अपसारणाय निरीक्षणे सहायतायै अभियाचनानां समाधानतन्त्रस्थापनाय च कथितम्। एतद्दिङ्निर्देशसन्दर्भे सर्वोच्चन्यायालयेन भणितं यत् अभियोगं धनदण्डनं च कर्तुं न शक्यते, विना उचितविधिना नियन्त्रणं कर्तुम् अपि न शक्यते। ध्यातव्यम् अस्ति यत् सर्वोच्चन्यायालयेन वेब सीरीज अर्थात् अन्तर्जालीयमनोरञ्जनशृङ्खलायाः ताण्डव इत्यस्याः सन्दर्भे अमेजन प्राइम वीडियो इत्यस्य समवायस्य भारतप्रमुखायाः अपर्णा पुरोहितवर्यायाः निगडनविषये एतत् सर्वं प्रख्यापितम् अस्ति। पर्यावरणस्य वैश्विकोर्जायाः च क्षेत्रे प्रधानमन्त्रिणः नरेन्द्रमोदिना नेतृत्वं पुनरेकवारं विश्वपटले रेखाङ्कितं। प्रधानमन्त्री मोदी यः शुक्रवासरे केम्ब्रिड्ज एनर्जी रिसर्च एसोसिएट्स वीक इति संस्थया वैश्विकोर्क पर्यावरण नेतृत्वपुरस्कारेण सम्मानितः। सैराविक वैश्विक ऊर्क पर्यावरणक्षेत्रे प्रतिबद्धनेतृत्वाय पुरस्कारोऽयं प्रदीयते। अस्मिन् अवसरे प्रधानमन्त्रिणा उक्तं यत् अस्माभिः प्राकृतिकसंसाधनानां विवेकपुरस्सरम् उपयोगः कार्यः। Dedicate this award to the people of our great motherland India. I dedicate this award to the glorious tradition of our land that has shown the way when it comes to caring for the environment. The core of trusteeship are collectiveness, compassion, and responsibility. Trusteeship also means using resource responsibly. If we overconsume resources, we are snatching it from someone else. It is on a similar lines that India is speaking about climate justice to help fight climate change. प्रधानमन्त्री नरेन्द्र मोदी यः स्वीडिश प्रधानमन्त्रिणा स्टीफन ऑफेनेन सह द्विपक्षीय सम्बन्धानां चर्चाम् अकरोत्। दृश्यश्रव्योपकरणैः आयोजितेऽस्मिन् उपवेशने कोविड महामार्याः परं द्वयोः देशयोः सहयोगदृढीकरणाय चर्चा अभूत्। आज के माहौल में सभी लाइक माइंडेड देशों के बीच कोऑर्डिनेशन, कोऑपरेशन और कोलैबोरेशन और महत्वपूर्ण हो गया है। डेमोक्रेसी, ह्यूमन राइट्स, रूल ऑफ लॉ, इक्वलिटी, फ्रीडम, जस्टिस जैसी शेयर्ड वैल्यूज हमारे संबंधों और आपसी सहयोग को मजबूती देते हैं। देशे सूच्यौषध प्रदान कार्यक्रमः प्रवर्तते। केन्द्रीय मंत्री प्रकाश जावडेकरः गिरिराज सिंहः च सूच्यौषधं स्वीकुरुताम्। सूच्यौषधे आपत्तिकरणं देशस्य वैज्ञानिकानापमानं समुद्घोषितं भाजपा दलेन। तत्रैव महाराष्ट्रे केरले च पुनरपि कोविड महामार्याः सर्वाधिकप्रकरणानि जायन्ते। अन्ये चापि अनेके मन्त्रिणः सूच्यौषधोपचारं स्व्यकुर्वन्।
नवदिल्ल्यां विश्वपुस्तकमेलापकस्य नवविंशतितमस्य कार्यक्रमस्य शुभारम्भः ह्यः अभवत्। कोरोनामहामार्याः कारणेन दिनचतुष्टयं जायमानस्य अस्य पुस्तकमेलापकस्य दृश्यश्रव्यपरान्तर्जालीयमाध्यमेन आयोजनं जायते। केन्द्रीयशिक्षामन्त्री रमेश पोखरियाल निशङ्कः ह्यः शुक्रवासरे अस्य मेलापकस्य उद्घाटनम् अकरोत्। अस्मिन् वर्षे मेलापकस्य विषयवस्तु राष्ट्रियशिक्षानीतिः 2020 भविष्यति। अवसरेऽस्मिन् शिक्षामन्त्रिणा उक्तं यत् कोरोना विकटपरिस्थितौ शिक्षानीतिः आयाता। इयं शिक्षानीतिः भारतं ज्ञानस्य केन्द्ररूपे प्रतिष्ठापयिष्यति। नई शिक्षा नीति 2020 की थीम रखी है। ऐसे विषम परिस्थितियों में भी भारत एक ऐसी नई शिक्षा नीति को लेकर आया है जो पूरी दुनिया को, भारत को एक न केवल नॉलेज के हब के रूप में करेगा, न केवल भारत के उस ज्ञान विज्ञान अनुसंधान नवाचार को अंतिम छोर से लेकर के और विश्व के स्तर तक पहुंचाएगा, बल्कि जो एक अच्छा मानव के साथ एक महामानव भी बनाएगा। भारत इंग्लैंड देशयोर्मध्ये अन्तिमा चतुर्थ निकष क्रिकेट स्पर्धा अहमदाबादस्य नरेन्द्र मोदी क्रिकेट क्रीडाङ्गणे प्रचलति। स्पर्धायाः द्वितीये दिवसे भारतेन 7 क्रीडकानां हानिः पुरस्सरं 94,200 धावनाङ्काः समर्जिताः। द्वितीयदिवसस्य क्रीडायाः आरम्भे जैक्ली चेन चेतेश्वर पुजारा 17 धावनाङ्केषु क्रीडातः बहिर्कृतः, तथा च दलनायकः विराट कोहली शून्याङ्के क्रीडातः बहिर्भूतः। भारतदलात् ऋषभ पन्तः उत्कृष्टप्रदर्शनं पुरस्सरं निकषस्पर्धायाः तृतीयं शतकं निर्मितवान्। तत्रैव वाशिङ्ग्टन् सुन्दरेणापि तृतीयम् अर्धशतकं विनिर्मितम्। प्रियप्रेक्षकाः, वार्तावली इति साप्ताहिककार्यक्रमस्य प्रसारणम् अद्य सायं 6 वादने भविष्यति। अस्य च पुनः प्रसारणं श्वः रविवासरे प्रातः 7:30 वादने भविष्यति। उद्धरेदात्मनात्मानं यथा गीताचार्यः वदति तथा सर्वेषामपि मार्गदर्शकं वाक्यमिदं। इच्छाशक्त्या संस्कृतज्ञानस्योच्चतमो सोपानानि प्राप्य समग्रः समाजः सम्प्रेरितः। आँखों में सारी रात जाएगी, तुमको भी कैसे नींद आएगी। ओ खोया खोया चा। वार्तासंस्करणम् एतत् सम्पद्यते। अधुना अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् शुभं मङ्गलम्।